कुत्र अस्ति इदानीं पद्मावती? गृहे किन्तु अपरस्मिन् स्थाने। कुत्र अस्ति? मम गृहे मयपुरे। ओहो, मयपुर समीचीनं वर्तते। आम्, इदानीं बहु समीचीनं। हाँ। नातीव शीतं, नातीव उष्णम्। ओके, समीचीनं। जन्माद्यस्य वदतु। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थ्येष्वभिज्ञः स्वरात् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृतं यथा विनिमयो यत्र त्रिसर्गो मृषा धम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतम् वेद्यां वस्तवमत्र वत्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुन्ध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भूरिभावुकाः एतावता अलं ननु सूचितेन गुणैः असा हरे नमः गुणैरसाम्ये अनतिशायिने अस्य हित्वा इतरां प्रार्थयतो विभूतिः यस्याङ्घ्रिरेणुं द्विषते अनभीप्सोः अथापि यत्पादनखावशिष्टं जगद्विरञ्चोपहृतार्हणाम्बः शेषं पुनात्यन्यतमो मुकुन्दात् पूनामलोके भगवत्पदार्थः। अनन्तरं यत्र अनुरक्ताः सहसैव धीराः व्यपोह्य देहादिषु संगमूढं व्रजन्ति तत्पारमहंस्य सत्यं यस्मिन् अहिंसो परमश्च धर्मः। परमहंसाश्रम प्राप्यं सत्यं ब्रह्म। यत्र अनुरक्ताः सहसैव धीराः व्यपोह्य देहादिषु संगमूढं व्रजन्ति तत्पारमहंस्य सत्यं यस्मिन् अहिंसो परमश्च धर्मः इति वर्तते। अर्थात् एवं उक्तेषु व्याप्तिम् उपपाद्य उक्तहेतुषु व्याप्तिम् उपपाद्य इदानीं पक्षे साध्यं निगमयन् महत्तमैकान्तपरायणत्वं विवृणोति। महत्तमैकान्तपरायणः कः? भगवान् विष्णुः। स एव महत्तमः, स एव एकान्तः, स एव परायणः। एवञ्च महत्तमश्च एकान्तश्च महत्तमैकान्तः, महत्तमैकान्तश्च परायणश्च महत्तमैकान्तपरायणः। तत्र इदानीं महत्तमैकान्तपरायणत्वं तत् इदेन विवृणोति। यत्र विष्णु अनुरक्ताः माहात्म्य ज्ञान अनुसारेण स्निग्धाः धीराः अत्र वर्तते। यत्र अनुरक्ताः सहसैव धीराः व्यपोह्य देहादिषु संगमूढम्। यत्र अनुरक्ताः धीराः अर्थात् यस्मिन् विष्णु अनुरक्ताः धीराः ते किं कुर्वन्ति? सहसैव माहात्म्य ज्ञानानुसारेण स्निग्धाः धीराः। स्निग्धाः स्नेहयुक्ताः। यस्य यावन्माहात्म्य ज्ञानं वर्तते तदनुसारेण ते भगवति अनुरक्ताः भवन्ति।
कस्यचित् महापुरुषस्य यदि विशेषम् अधिकं ज्ञानम् उपलभ्यते तर्हि स तु पुनः विष्णु अधिकरूपेण अनुरक्तो भवति। यस्य पुरुषस्य तस्मादपि किञ्चित् न्यूनं माहात्म्यज्ञानादिकं भगवति वर्तते चेत् तर्हि किञ्चित् न्यूनमेव सः भगवति अनुरक्तो भवति। एवञ्च यस्य यादृशं ज्ञानं भगवति वर्तते तत्तज्ज्ञानानुसारेण भगवत्पादेषु अनुरक्ताः भवन्ति। ते एव स्निग्धाः धीराः धीराः इति उच्यन्ते। ते एव ते धीराः स्निग्धाः धीराः हरिविषयकबुद्धौ रममाणाः। ते धीराः सहसैव धीराः हरिविषयकबुद्धौ रममाणाः। ते किं कुर्वन्ति? देहादिषु संघम् ऊढं व्यपोह्य ते संगम ऊढं बहुकालात् अस्माकं देहादिषु यः संगः वर्तते ऊढं संघम् अत्यन्तं प्ररूढं यत् संगम वर्तते तत् संगम व्यपोह्य निरस्य यस्मिन् परमहंसाश्रमे अहिंसा विहित हिंसाया अपि अकरणम् विहित हिंसायाः अपि अकरणम् अर्थात् ते अहिंसाम् अर्थात् यागीय हिंसा या वर्तते सा हिंसा विहित हिंसा इति शास्त्रेषु उच्यते। परन्तु तादृश हिंसामपि ते न कुर्वन्ति। कस्यचित् प्राणिनः अपकारं सर्वदा न कुर्वन्ति। तादृशाः स्निग्धाः स्नेहयुक्ताः धीराः जनाः तदेव उच्यते यस्मिन् अहिंसोपरमश्च अहिंसः अहिंसा विहितहिंसायाः अपि अकरणम् उपरमः विषयनिवृत्तिश्च। उपरमः नाम निवृत्तिः। कुत्र उपरमः? विषयेषु अथवा विषयात् उपरमः। विषयात् ते निवृत्तः निवृत्तिः निवृत्तिश्च निवृत्तिश्च धर्मः। एवञ्च तादृशाः जनाः तत् पारमहंस्य सत्यं व्रजन्ति। पारमहंस्य सत्यं यद्वर्तते तद्व्रजन्ति। परमहंस संबंधी सत्यवचनम् इत्यन्यथा प्रतीति निवारणाय अत्र पारमहंस सत्यम् इत्यस्य अभिप्रायं श्रीमदाचार्याः विवृण्वन्ति। किं वदन्ति? परमहंसाश्रमप्राप्यं सत्यं नाम ब्रह्म इत्यर्थः। परमहंसाः किं प्राप्तुमिच्छन्ति? ब्रह्म प्राप्तुमिच्छन्ति। अतः पारमहंस्य सत्यम् इत्यस्य अर्थः कः? परमहंसैः मुनिभिः सन्यासिभिः प्राप्यं यत् सत्यं वर्तते सत्यात्मकं ब्रह्म वर्तते तत् पारमहंस्य सत्यं ब्रह्म एव पारमहंस सत्यं। तादृश पारमहंस्य सत्यं व्रजन्ति ते प्राप्नुवन्ति इत्यर्थः। एवञ्च पारमहंस्यञ्च तत् सत्यञ्च पारमहंस सत्यम्। अनेन महत्तमाः परमहंसाः के परमहंसाः? ब्रह्माद्याः परमहंसाः मौनवत् इतरेषाम् अपि उपदेशात् वचनात् तेषां विषयवैराग्य भक्ति ज्ञानादिना एकान्तेन नियमेन परायणश्च परायणः अर्थात् चरमप्राप्यः इति महत्तमैकान्तपरायणत्वम् इति
यत्पूर्वम् अस्माभिः कथितं तदिदानीं विवृतं भवति इत्युच्यते। यो अनन्तशक्तिः इत्यारभ्य यत्रानुरक्ताः इत्यन्तानां यत्शब्दानां कुतः पुनः इति पूर्वश्लोकस्थेन तस्य इत्यनेन अन्वयः अस्माभिः करणीयः इति एतावदुक्तम् अत्र। एवञ्च अत्र तात्पर्यं किं? यत्रानुरक्ताः सहसैव धीराः व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्य सत्यं यस्मिन् अहिंसो परमश्च धर्मः। यस्मिन् विषये अहिंसो परमः भवति, अर्थात् कामपि हिंसां ते न कुर्वन्ति। एवञ्च ब्रह्म विषये अर्थात् ब्रह्म प्राप्तुं ते अहिंसो परमः। अहिंसा या वर्तते तदपि अकरणम्। अनन्तरम् उपरमः, अहिंसायाम् उपरमः अथवा अहिंसायाः उपरमः इति नार्थः। अहिंसा अनन्तरम् उपरमश्च, अहिंसा अकरणम् उपरमश्च इति। उपरमः नाम विषयात् उपरमः इत्यर्थः। एवञ्च तादृशाः धीराः जनाः भगवन्तं ते प्राप्नुवन्ति इत्यर्थः। यत्रानुरक्ताः सहसैव धीराः व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्य सत्यं यस्मिन् अहिंसो परमश्च धर्मः। एवञ्च केचन ज्ञानिनः भवन्ति, ते अनुरक्ताः। अनुरक्ताः इत्यस्य अर्थः कः? स्नेहयुक्ताः, स्निग्धाः इत्यर्थः। कुत्र स्निग्धाः? यत्र। यत्र इत्यस्य मुकुन्दे भगवति, भगवति श्रीकृष्णे अनुरक्ताः स्निग्धाः धीराः विषयवार्तानिवृत्तायां बुद्धौ रताः सन्तः। धीराः इति अस्माकं शास्त्रे धीरः कः भवति? धीरः नाम वीरत्वं धीरत्वं। वीरो नाम प्रारब्धस्य अन्तगामित्वं वीरत्वं। धीरत्वं नाम विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः। अस्माकं मनसः विकारं कर्तुं शक्ताः पदार्थाः अस्माकं परितः भवन्ति, तथापि यस्य मनः विकारं नैव आप्नोति स तु पुरुषः। अतः विषयवार्ता निवृत्त विमर्शन ज्ञानेन ते व्यपोह्य परमहंस सत्य सत्यं नाम साधूनयुक्तं यस्मिन् परमहंसाश्रमे अहिंसा विहिताहिंसा वर्जनम् उपरमः। उपरमः इत्यस्य अन्यः अर्थोऽपि अत्र वर्तते। उपरमः शिवः इत्यर्थः। अथवा
समरति उपहरः विष्णुः तात् विषयनिवृत्तिर्वा धर्मः तदेव उपरमः इति उच्यते। अर्थात् उग्रं रुद्रम् अपि यः संहरति विष्णुः तस्मिन् रमां कुर्वन्ति। अर्थात् विषयपदात् निवृत्तिः इत्यपि अर्थः वर्तते। एवञ्च अनेन मुक्तिदानमपि सर्वोत्तमत्वद्योतकम्। एवञ्च तेषामेव मुक्तिर्भवति। एवञ्च मुक्तिदाता कः स एव भगवान् वर्तते इति अत्र अर्थद्वयम्। उपरमः इति शब्दस्य त्रिविक्रम हरये नमः वर्तते वा त्रिविक्रमः? आम् पूर्वं बहु असमीचीनं श्रुतं। तत्र व्यत्यासः बहुवारं जातः व्यत्यासः अन्तर्जालीय मध्ये सम्पर्कः समीचीनः। उपरम इत्यस्य अन्यः अर्थः रुद्रम् रुद्रम् रुद्रं पातीति पः अर्थात् रुद्रं रक्षति अथवा रुद्रं पिबति इत्यस्य संहरति इत्यर्थः। एवञ्च उप इत्यस्य रुद्रसंहारकः विष्णुः इत्यर्थः। तस्मिन् विष्णौ रमः नाम रमणं रतिः सः धर्मः विहितः अथवा उपरमः इत्यस्य निवृत्तिः इत्यर्थः। कस्मात् निवृत्तिः? विषयसङ्गात् निवृत्तिः इत्यर्थः। सोऽपि धर्मः विहितः। एवञ्च विषयधर्मनिवृत्तिः यत्र वर्तते सः पुरुषः विष्णुमेव प्राप्नोति इत्यर्थः। यत्र अनुरक्ताः सहसैव धीराः व्यपोह्य देहादिषु सङ्गमूढम् व्रजन्ते तत्पारमहंस्य सत्यं यस्मिन् अहिंसो परमश्च धर्मः। स एव धर्मः भगवति। अहिंसो परमः यत्र वर्तते अहिंसो परमश्च धर्मः यत्र वर्तते तादृशः पुरुषः विष्णुं प्राप्नोति इत्यर्थः। अस्माकं ग्रन्थे चतुर्थपादः किञ्चित् भिन्नः। तत्र यस्मिन् अहिंसोपशमः धर्मः। समीचीनम्। उभयस्यापि अर्थस्तु समानः। अर्थः सामान्यः वर्तते। उपरमः उपशमः उभयमपि समानं भवति। उपशमः इति भवति। उप इत्यस्य स एव अर्थः भवति। शमः इति वर्तते। अत्र रमः नाम रमणं, शमः इति वक्तुमपि शक्यते। एवञ्च यस्मिन् उपरमः अथवा उपशमः विषयपदार्थात् उपशमः निवृत्तिः इत्येव अर्थः भवति। अहं हि पृष्टोस्य गुणान् भवद्भिः आचक्ष आत्मावगमोऽत्र यावान् नमः पतन्त्यात्मसमं पतत्रिणस्तथातमं विष्णुगतिं विभज्यतः। अयं श्लोकः अत्यन्तं समीचीनः, इम्पार्टेण्ट् इति लेखनीयम्। सर्वत्र संस्कृत कथनमध्ये तदा तदा इदं वाक्यम् अस्माभिः उच्यते, नवः पतन्त्यात्मसमं पतत्रिणः इति। तत् अंडर्लैन् करणीयं। नवः पतन्त्यात्मसमं पतत्रिणः। पतत्रिणः पक्षिणः किं कुर्वन्ति? आत्मसमं नवः पतन्ति। आत्मसमम् इत्यस्य स्वकीय शक्त्यनुसारेण आकाशे प्रदेशे ते डयन्ते, डयनं कुर्वन्ति। कश्चन पक्षी बहु उपरि गच्छति, अपरः पक्षी
तस्मादपि अधिकं गन्तुं समर्थो भवति। एवञ्च यस्य पक्षिणः यावती शक्तिर्वर्तते तां शक्तिमनुसृत्य ते पक्षिणः आकाशप्रदेशे उपरि उपरि ढयन्ते। यथा अस्माभिरपि तथैव तदेव उच्यते नवः पतन्त्यात्मसमं पतत्रिणः यथा तथा समं विष्णुगतिं विपश्चितः। तद्वदेव विष्णोः स्थानमपि विपश्चितः समं गच्छन्ति इत्यर्थः। अस्य हरे तदेव उच्यते अहम्मि पृष्टः अस्य गुणान् भवद्भिः अचक्ष। अस्य हरेः गुणान् वक्तुं भवद्भिः पृष्टः अहम्। इदानीं सूतपुराणिकः वदति हरेः गुणान् वक्तुं भवद्भिः पृष्टः अहम्। अत्र हरिगुणेषु आत्मावगमः यावत्पर्यन्तम् आत्मावगमः वर्तते, आत्मनः मम अवगमः ज्ञानं वर्तते, तावदहम् आचक्षे, तावद्व्याकर्तुम् अहं समर्थो अस्मि। हरेः गुणाः बहवः वर्तन्ते, अनन्तानन्ताधिकगुणाः वर्तन्ते, परन्तु हरिगुणान् पूर्णरूपेण नाहं वक्तुं समर्थः। यावत् सामर्थ्यं मम वर्तते तावदहम् आचक्षे, अहं वक्तुं समर्थः, अहं व्याकरिष्ये इत्यर्थः। कुतः सर्वमपि वक्तुं शक्यते किल इति चेत् नैव, मम तावती शक्तिर्नास्ति, तावत् सामर्थ्यं मम नास्ति। तदानीम् उच्यते नवः पतन्त्यात्मसमं पतत्रिणः। पतत्रिणः किं कुर्वन्ति? यावती शक्तिर्वर्तते तस्मिन् पक्षिणी तावत्पर्यन्तं डयनं करोति इति वर्तते। तथा तद्वदेव नवः पतन्त्यात्मसमं पतत्रिणस्तथा समं विष्णुगतिं विपश्चितः। तदेव विष्णुगतिं विपश्चितः। तद्वदेव विपश्चितः ये वर्तन्ते गुणानाम् अनन्तत्वात् कस्यापि सर्वात्मना ज्ञातुं शक्तिः नास्ति। अतः न केवलम् अहमेव अशक्तः, किन्तु अतीत अनागत वर्तमानाः ब्रह्मादयः सर्वेपि एवमेव हरिगुणविषये इति सोदाहरणम् आह नवः पतन्त्यात्मसमं पतत्रिणः। पतत्रिणः पक्षिणः नवः आत्मसमं स्वशक्त्यनुसारेण पतन्ति। शक्त्यभावादेव उपरमन्ति। न नभो अवसानात् अनन्तत्वात् अस्य तथा ब्रह्मादयः विपश्चितः ज्ञानिनः विष्णुगतिं विष्णुज्ञानं प्रति किं कुर्वन्ति? समं यतन्ते। स्वकीयशक्त्यनुसारेण भगवद्ज्ञानं सम्पादयितुं ते शक्यन्ते। अनन्तरं यतन्ते, प्रयतन्ते। शक्त्यभावात् उपरमन्ति। न गोविन्दगुणानां मितत्वात्। अमितगुणाः सः गोविन्दः, अमितगुणवान् सः गोविन्दः। अतः पूर्णरूपेण भगवद्गुणानां ज्ञानं कस्यापि न भवति। यावत् ज्ञानं वर्तते, यावत् शक्तिर्वर्तते तावत् तेपि जानन्ति। अतः मां पृष्टवन्तः भवन्तः के शौनकादयः, भवन्तः मां पृष्टवन्तः हरिगुणान् वक्तुम्। अहं पूर्णरूपेण हरिगुणान् वक्तुं नाहं समर्थः, अपरिमितत्वात्। अतः अत्र नवः पतन्त्यात्मसमं पतत्रिणः इति दृष्टान्तेपि नवः इति दृष्टान्तः अत्र प्रयुक्तः। कुतः इति चेत् नवसः आनन्त्यात्। एतावदेव वर्तते नवः इति वर्तते वा? यावत्पर्यन्तम् उपरि उपरि गन्तुम् अस्माकं सामर्थ्यं वर्तते तावत्पर्यन्तमपि नवः वर्तते एव। नवस्य अवसानं, नवसः अवसानम् इति नास्ति किल।
तद्वदेव भगवद्गुणानामपि अवधानत्वं नास्ति अमितगुणत्वम् इति कथयितुमेव नभः पतन्त्यात्मतमं पदत्रिणः इति अयं स तु तादृश उदाहरणम् अत एव दत्तम्। अतः ब्रह्मादीनामपि यावज्ञानं वर्तते तावान् तादृशगुणान् वक्तुं तेऽपि समर्थाः भवन्ति। अहं पुनः अत्यन्तम् अल्पोऽस्मि, अतः किञ्चिदेव गुणान् यावच्छक्तिरस्ति मयि तावत् तादृशगुणान् वर्णयितुमेव अहं समर्थोऽस्मि, न पूर्णरूपेण भगवद्गुणान् इति सूतपुराणिकोऽपि शौनकादीन् प्रति उवाच। अहं हि पृष्टोऽस्य गुणान् भवद्भिराचक्ष आत्मावगमोऽत्र यावान् न पतन्त्यात्मतमं पदत्रिणस्तथा तमं विष्णुगतिं विपच्युतः। हरये नमः। श्रीकृष्णार्पणमस्तु। हरे नमः। हरे नमः। हरे नमः। हरे नमः। हरे नमः। पद्मावती ज्ञातं वा?